नमः। प्रणम्य शिरसा देवं नारायणमशेषगं रमावक्षोजकस्तूरी पङ्कमुद्रितवक्षसं श्रियः पतिमहं वन्दे श्रीवैकुण्ठनिकेतनं पञ्चरात्र प्रवक्तारम् आद्यं नारायणं गुरुं शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। अंदरू वारी वारी गोत्रमुलु నామధేయము నక్షత్రము కుటుంబంలోని సభ్యుల పేర్లు ఒకసారి మనసులో సంకల్పించండి. எல்லாரும் அவளுடைய கோத்திரம் நாமதேய நட்சத்திரம் குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசில் ஒரு வாட்டி சங்கல்பம் பண்ணுங்க. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜயவீரிய அபய आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवांछता फलसिद्ध्यर्थं आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं श्री पद्मावती श्रीनिवास कृपाकटाक्षसिद्ध्यर्थं कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु। गोविंदा गोविंदा।
चतुष्टोमेन राध्वा चतुष्टोमेन कृतेनायानामुत्तरे हन् एकविगुंशे प्रतिष्ठायां प्रतिष्ठति एकविगुंशात् प्रतिष्ठाया ऋतूनन्वारोहति ऋतवो वै पृष्ठानि ऋतवः संवत्सरः ऋतुष्वेव संवत्सरे प्रतिष्ठाया देवता अभ्यारोहति षट्परयः पृष्ठं भवन्त्यन्यदन्यच्छन्दः अन्येऽन्येव एते पशव आलभ्यन्ते तेव ग्राम्याः तेवारण्याः अहरेव रूपेण समर्थयति अथो अह्न एवेष बलिष्क्रियते तदाहुः अपशवो वा एते यदजावयश्चारण्याश्च एते वै सर्वे पशवः यद्गव्या इति गव्यान् पशूनुत्तमे हन्ना लभते तेनैवोभयान् पशूनवरुन्धे प्राजापत्या भवन्ति अनभिजितस्याभिजित्यै सौरीर्नवश्वेता वशा अनुबन्ध्या भवन्ति अन्तत एव ब्रह्मवर्चसमवरुन्धे सोमाय स्वराज्ञेनो वाहावनड्वाहाविति पशूना लभते अहोरात्राणामभिजित्यै पशुभिर्वा एष व्यर्ध्यते यो अश्वमेधेन यजते शकलं कल्माशङ्किकिदीबिम्बिदीगजमिति त्वाष्ट्रान् पशूना लभते पशुभिरेवात्मानगं समर्थयति ऋतुभिर्वा एष व्यर्ध्यते यो अश्वमेधेन यजते इषङ्गास्त्रयो वा सन्ता इत्युर्दुपशूना लभते ऋतुभिरेवात्मानगं समर्थयति आवा एष पशुभ्यो वृष्यते यो अश्वमेधेन यजते पर्यग्निकृता उत्सृजन्त्यना आव्रस्काय प्रजापतिरकामयत महानन्नादस्यामिति स एतावश्वमेधे महिमानावपश्यत् तावगृह्णीता ततो वै स महानन्नादोऽभवत् यः कामयेत महानन्नादस्यामिति स एतावश्वमेधे महिमानौ गृह्णीता महानेवान्नादो भवति यजमानदेवत्या वै वपा राजा महिमा यद्वपां महिम्नो भयतः पर्यजति यजमानमेव राज्येनो भयतः परिगृह्णाति पुरस्तात् स्वाहाकारा वा अन्ये देवाः उपरिष्टात् स्वाहाकारा अन्ये ते वा एतेष्व एव मेध्य उभयेव रुध्यन्ते यद्वपां महिम्नो भयतः पर्यजति तानेवोभयान् प्रीणाति वैश्वदेवो वा अश्वः संयत्प्राजापत्यं कुर्यात् या देवता अपि भागाः व्यर्थयेत् देवताभ्यः समदं दद्यात् स्तेगान्दग्ष्ट्राभ्यां मण्डूकाञ्जम्भेभिरिति आज्यमवदानं कृत्वा प्रतिसङ्ख्यायमाहुतिर्जुहोति या एव देवता अपि भागाः ता भागधेयेन समर्थयति न देवताभ्यः समदं दधाति चतुर्दशैताननुवाकान् जुहोत्यनन्तरित्यै प्रयासाय स्वाहेति पञ्चदश वा अर्धमासस्य रात्रयः अर्धमासशः संवत्सर आप्यते देवासुराः संयत्ता आसन् ते ब्रुवन्नग्नयस्विष्टकृतः अश्वस्य मेध्यस्य वयमुद्धारमुद्धरामहै अथैतानभिभवामेति ते लोहितमुदहरन्त ततो देवा अभवन् परासुराः यत्स्विष्टकृद्भ्यो लोहितं जुहोति भ्रातृव्याभिभूत्यै भवत्यात्मना परास्य भ्रातृव्यो भवति गोमृगकण्ठेन प्रथमामाहुतिं जुहोति पशवो वै गोमृगः रुद्रोऽग्निस्विष्टकृत् अन्तर्दधाति न तत्र रुद्रः पशूनभिमन्यते अश्वशफेन द्वितीयामाहुतिं जुहोति पशवो वा एकशफं रुद्रोऽग्निस्विष्टकृत् रुद्रादेव पशूनन्तर्दधाति अथो यत्रैषाहुतिर्हूयते तत्र रुद्रः पशूनभिमन्यते
अयस्मयेन कमण्डलुना तृतीया आहुतिञ्जुहोत्यायास्यो वै प्रजाः रुद्रोऽग्निस्विष्टकृते रुद्रादेव प्रजा अन्तर्दधाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रः प्रजा अभिमन्यते अश्वस्य वा आलब्धस्य तदश्वस्तोमीयमभवत् यदश्वस्तोमीयम् जुहोति समेधमेवैनमालभते आज्येन जुहोति मेधो वा आज्यम् मेधो अश्वस्तोमीयम् मेधेनैवास्मिन् मेधम् दधाति षट्त्रिगुंशतम् जुहोति षट्त्रिगुंशदक्षरा बृहति बार्हता पशवः सा पशूनां मात्रा पशूनेव मात्रया समर्थयति सा यद्भूयसीर्वाकनीयसीर्वा जुहुयात् पशून्मात्रया व्यर्थयेत् षट्त्रिगुंशतम् जुहोति षट्त्रिगुंशदक्षरा बृहति बार्हता पशवः सा पशूनां मात्रा पशूनेव मात्रया समर्थयति अश्वस्तोमीयगम् भूत्वा द्विपदा जुहोति द्विपाद्वै पुरुषोद्विप्रतिष्ठः तदेनं प्रतिष्ठया समर्थयति तदाहुः अश्वस्तोमीयं पूर्वगम् होतव्या द्विपदा इति अश्वो वा अश्वस्तोमीयम् पुरुषोद्विपदाः अश्वस्तोमीयगम् भूत्वा द्विपदा जुहोति तस्माद्विपाच्चतुष्पादमत्ति अथो द्विपद्येव चतुष्पदः प्रतिष्ठापयति द्विपदा भूत्वा नान्यामुत्तरामाहुतिम् जुहुयात् यदन्यामुत्तरामाहुतिम् जुहुयात् प्रप्रतिष्ठायाश्च वेत द्विपदा अन्ततो जुहोति प्रतिष्ठित्यै प्रजापतिरश्वमेधमसृजत सोऽस्मात् सृष्टोपाक्रामत् तञ्यज्ञक्रतुभिरन्वयीच्छत् तञ्यज्ञक्रतुभिर्नान्वविन्दत् तमिष्टिभिरन्वयीच्छत् तमिष्टिभिरन्वविन्दत् तदिष्टीनामिष्टित्वम् यत्संवत्सरमिष्टिभिर्यजते अश्वमेव तदन्विच्छति सावित्र्यो भवन्ति इयं वै सविता यो वा अस्यां नश्यति यो निलयते अस्यां वावतं विन्दन्ति न वा इमान् कश्चनेत्याहुः तिर्यङ्गोर्ध्वोद्येतुमर्हतीति यत्सावित्र्यो भवन्ति सवितुर्प्रसूत एवैनमिच्छति ईश्वरो वा अश्वप्रमुक्तः परां परावतं गन्तोः यत्सायन् धृतीर्जुहोति अश्वस्य यत्यैधृत्यै यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्छति यत्सायन् धृतीर्जुहोति अश्वस्यैव यत्यैधृत्यै तस्मात् सायं प्रजाः क्षेम्या भवन्ति यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्छति तस्माद्दिवा नष्टैष एति यत्प्रातरिष्टिभिर्यजते सायं धृतीर्जुहोति अहोरात्राभ्यामेवैनमन्विच्छति अथो अहोरात्राभ्यामेवास्मै योगक्षेमं कल्पयति अपवा एतस्मात् श्रीराष्ट्रं ग्रामति यो अश्वमेधेन यजते ब्राह्मणो वीणागाथिनौ गायतः श्रिया वा एतद्रूपं यद्वीणा श्रियमेवास्मिन् तद्धत्तः यदा खलु वै पुरुषः श्रियमश्नुते वीणा आस्मै वाद्यते तदाहुः यदुभौ ब्राह्मणौ गायेत प्रभ्रगं शुकास्मात् श्री स्यात् न वै ब्राह्मणे श्रीरमत इति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगं राजन्यः तथा हास्य ब्रह्मणा च क्षत्रेण चोभयतः श्रीः परिगृहीता भवति तदाहुः यदुभौ दिवा गायेत अपास्माद्राष्ट्रं क्रामेत्
न वै ब्राह्मणे राष्ट्रगं रमत इति यदा खलु वै राजा कामयते अथ ब्राह्मणं जिनाति दिवा ब्राह्मणो गायेत् नक्तगं राजन्यः ब्रह्मणो वै रूपमहः क्षत्रस्य रात्रिः तथाहास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रं परिगृहीतं भवति इत्यददा इत्ययजथा इत्यपच इति ब्राह्मणो गायेत् इष्टापूर्तं वै ब्राह्मणस्य इष्टापूर्तेनैवैनगं स समर्थयति इत्यजिना इत्ययुध्यथा इत्यमुखं सङ्ग्राममहन्निति राजन्यः युद्धं वै राजन्यस्य युद्धेनैवैनगं स समर्थयति अक्लुप्ता वा एतस्यर्तव इत्याहुः यो अश्वमेधेन यजत इति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट् सम्पद्यन्ते षड्वा ऋतवः ऋतूनेवास्मै कल्पयतः ताभ्यागं सर्गस्थाय अनोयुक्ते च शते च ददाति आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वेषु वा एषु लोकेषु मृत्यभोन्वायत्ताः तेभ्यो यदाहुतिर्नजुहुजात् लोके लोक एनं मृत्युर्विन्देत् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यभिपूर्वमाहुतिर्जुहोति लोकाल्लोकादेव मृत्युमवयजते नैनं लोके लोके मृत्युर्विन्दति यदमुष्मै स्वाहामुष्मै स्वाहेति जुह्वत्सञ्चक्षीत बहु मृत्युममित्रं कुर्वीत मृत्यवे स्वाहेत्येकस्मा एवैकाञ्जुहुयात् एको वा अमुष्मिन् लोके मृत्युः अशनया मृत्युरेव तमेवामुष्मिन् लोके वयजते भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिं जुहोति भ्रूणहत्यामेवावयजते तदाहुः यद्भ्रूणहत्या पात्र्याथ कस्माद्यज्ञेऽपि क्रियत इति अमृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वावमृत्युरिति यद्भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिं जुहोति मृत्युमेवाहुत्या तर्पयित्वा परिपाणं कृत्वा भ्रूणग्ने भेषजं करोति एतागं हवै मुण्डिभ औदन्यवः भ्रूणहत्यायै प्रायश्चित्तिं विदाञ्चकार यो हास्यापि प्रजायां ब्राह्मणगं हन्ति सर्वस्मै तस्मै भेषजं करोति जुम्बकाय स्वाहेत्यवभृत उत्तमामाहुतिं जुहोति वरुणो वै जुम्बकः अन्तत एव वरुणमवयजते खलतेर्विक्तिधस्य शुक्लस्य पिङ्गाक्षस्य मूर्धं जुहोति एतद्वै वरुणस्य रूपं रूपेणैव वरुणमवयजते वारुणो वा अश्वः तन्देवतया व्यर्थयति यत्प्राजापत्यं करोति नमो राज्ञे नमो वरुणायेत्याह वारुणो वा अश्वः स्वयैवैनं देवतया समर्थयति नमोऽश्वाय नमः प्रजापतय इत्याह प्राजापत्यो वा अश्वः स्वयैवैनं देवतया समर्थयति नमोऽधिपतय इत्याह धर्मो वा अधिपतिः धर्ममेवावरुन्धे अधिपतिरस्यधिपतिं मा कुर्वधिपतिरहं प्रजानां भूयासमित्याह अधिपतिमेवैनगं समानानां करोति मां देहि मयि देहीत्याह आशिषमेवैतामाशास्ते उपाकृताय स्वाहेत्युपाकृते जुहोति स्वाहेति नियुक्ते जुहोति हुताय स्वाहेति हुते जुहोति येषां लोकानामभिजित्यै प्रभा एष एभ्यो लोकेभ्यस्यवते यो अश्वमेधेन यजते आग्नेयमयी इन्द्राग्नमाश्विनं तान् पशूना लभते प्रतिष्ठित्यै यदा आग्नेयो भवति अग्निः सर्वा देवताः देवता एवावरुन्धे ब्रह्म वा अग्निः क्षत्रमिन्द्रः यदैन्द्राग्नो भवति ब्रह्मक्षत्रे एवावरुन्धे यदा अश्विनो भवति
आशिषामवरुध्यै त्रयो भवन्ति त्रय इमे लोकाः येष्वेव लोकेषु प्रतितिष्ठति अग्नये गम्भोमुचेष्टाकपाल इति दश हविषमिष्टिन्नत्वपति दशाक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे अग्नेर्मन्वे प्रथमस्य प्रचेतस इति याज्यानुवाक्या भवन्ति सर्वत्वाया यद्यश्वमुपतपद्विन्देत् आग्नेयमष्टाकपालं निर्वपेत् सौम्यञ्चरं सावित्रमष्टाकपालं यदा आग्नेयो भवति अग्निः सर्वा देवताः देवताभिरेवैनं भिषज्यति यत्सौम्यो भवति सोमो वा ओषधीनागं राजा याभ्य एवैनं विन्दति ताभिरेवैनं भिषज्यति यत्सावित्रो भवति सवितृप्रसूत एवैनं भिषज्यति एताभिरेवैनं देवताभिर्भिषज्यति अगदो हैव भवति पौष्णं चरुन्निर्वपेत् यदि श्लोणः स्यात् पूषा वैश्लौण्यस्य भिषक् स एवैनं भिषज्यति अश्लोणो हैव भवति रौद्रं चरुन्निर्वपेत् यदि महती देवताभिमन्येत एतद्देवत्यो वा अश्वः स्वयैवैनं देवतयाभिषज्यति अगतो हैव भवति वैश्वानरं द्वादशकपालं निर्वपेन्मृगाखरे यदि नागच्छेत् इयं वा अग्निर्वैश्वानरः इयमेवैनमर्चिभ्यां परिरोधमानयति आहैव सुत्यमहर्गच्छति यद्यधीयात् अग्नये गम्भोमुचेष्टाकपालः सौर्यं पयः वायव्य आज्यभागः यजमानो वा अश्वः अगंहसा वा एष गृहीतः यस्याश्वो मेधाय प्रोक्षितोऽध्येति यदगंहोमुचे निर्वपति अगंहस एव तेन मुच्यते यजमानो वा अश्वः रेतसा वा एष व्यर्थ्यते यस्याश्वो मेधाय प्रोक्षितोऽध्येति सौर्यगं रेतः यत्सौर्यं पयो भवति रेतसैवैनगं स समर्थयति यजमानो वा अश्वः गर्भैर्वा एष व्यर्थ्यते यस्याश्वो मेधाय प्रोक्षितोऽध्येति वायव्या गर्भा आह यद्वायव्य आज्यभागो भवति गर्भैरेवैनगं स समर्थयति अथो यस्यैषाश्वमेधे प्रायश्चित्तिः क्रियते इष्ट्वावसीयान् भवति
पापीयागस्तु स्यात् आप्तानि वा एतस्य छन्दागुंसि य ईजानः तानि क एतावदाशु पुनः प्रयुञ्जीतेति सर्वा वै सग्स्थिते यज्ञे वागाप्यते साप्ता भवति यातयाम्नि ब्रूवीकृते बहि भवत्यरुष्कृता सा न पुनः प्रयुज्येत्याहुः द्वादशैव ब्रह्मोदनान् सग्स्थिते निर्वपेत् प्रजापतिर्वा ओदनः यज्ञः प्रजापतिः उपनामुकयेन यज्ञो भवति न पापीयान् भवति द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सर एव प्रतितिष्ठति एष वै विभोर्नाम यज्ञः सर्वगं ह वै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रभोर्नाम यज्ञः सर्वगं ह वै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगं ह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगं ह वै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगं ह वै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगं ह वै तत्र व्यावृत्तं भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगं ह वै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगं ह वै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वा अतिव्याधी नाम यज्ञः आह वै तत्र राजन्योऽतिव्याधी जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषो ह वै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै क्लुप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते तार्प्येणाश्वगं संज्ञपयन्ति यज्ञो वै तार्प्यं यज्ञेनैवैनगं समर्थयन्ति यामेन साम्ना प्रस्तोतानुपतिष्ठते यमलोकमेवैनं गमयति तार्प्ये च कृत्यधिवासे चाश्वगं संज्ञपयन्ति एतद्वै पशूनागं रूपं रूपेणैव पशूनवरुन्धे हिरण्यकशिपु भवति तेजसोऽवरुध्यै रुक्मो भवति सुवर्गस्य लोकस्यानुख्यात्यै अश्वो भवति प्रजापतेराप्यै अस्य वै लोकस्य रूपं तार्प्यम् अन्तरिक्षस्य कृत्यधिवासः दिवो हिरण्यकशिपु आदित्यस्य रुक्मः प्रजापतेरश्वः इममेव लोकं तार्प्येणाप्नोति अन्तरिक्षं कृत्यधिवासेन दिवगं हिरण्यकशिपुना आदित्यगं रुक्मेण अश्वेनैव मेध्येन प्रजापते सायुज्यगं स लोकतामाप्नोति एतासामेव देवतानागं सायुज्यं साष्टितागं समानलोकतामाप्नोति
योऽश्वमेधेन यजते य उचैनमेवं वेद आदित्याश्चाङ्गिरसश्च सुवर्गे लोके स्पर्धन्त तेऽङ्गिरस आदित्येभ्यः अमुमादित्यमश्वग्श्वेतं भूतं दक्षिणामनयन् ते ब्रुवन् यन्नो नेष्ट सवर्यो भूदिति तस्मादश्वगं सवर्येत्याह्वयन्ति तस्माद्यज्ञे वरो दीयते यत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वो नाम यच्छ्वयदरुरासीत् तस्मादर्वा नाम यत्सद्यो वाजान् समजयत् तस्माद्वाजी नाम यदसुराणान् लोकानादत्तान् तस्मादादित्यो नाम अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम् यदश्वमेधेऽग्नौचित्य उत्तरवेदिमुपवपति योनिमन्तमेवैनमायतनवन्तं करोति योनिमानायतनवान् भवति य एवं वेद प्राणापानौ वा एतौ देवानां यदर्काश्वमेधौ प्राणापानावेवावरुन्धे ओजो बलं वा एतौ देवानां यदर्काश्वमेधौ ओजो बलमेवावरुन्धे अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम् यदश्वमेधेऽग्नौचित्य उत्तरवेदिं छिनोति तावर्काश्वमेधौ अर्काश्वमेधावेवावरुन्धे अथो अर्काश्वमेधयोरेव प्रतितिष्ठति प्रजापतिं वै देवाः पितरम् पशुं भूतं मेधाया लभन्त तमालभ्योपावसन् प्रातर्यष्टास्मः इति एकं वा एतद्देवानामहः यत्संवत्सरः तस्मादश्वः पुरस्तात् संवत्सर आलभ्यते यत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वः यत्सद्यो मेधो भवत् तस्मादश्वमेधः वेदुकोऽश्वमाशुं भवति य एवं वेद यद्वै तत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वः प्रजापतेः पशूनामनुरूपतमः आस्य पुत्रः प्रतिरूपो जायते य एवं वेद सर्वाणि भूतानि संभृत्या लभते समेनं देवास्तेजसे ब्रह्मवर्चसाय भरन्ति योऽश्वमेधेन यजते यवुचैनमेवं वेद एतद्वै तद्देवा एतान् देवता पशुं भूतं मेधाया लभन्त यज्ञमेव यज्ञेन यज्ञमयजन्त देवाः कामप्रयज्ञमकुर्वत ते मृतत्वमकामयन्त ते मृतत्वमगच्छन् योऽश्वमेधेन यजते देवानामेवायनेनैति प्राजापत्येनैव यज्ञेन यजते कामप्रेण अपुनर्मारमेव गच्छति एतस्य वै रूपेण पुरस्तात् प्राजापत्यवृषभं तु परं बहुरूपमालभते सर्वेभ्यः कामेभ्यः सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति योऽश्वमेधेन यजते
य उचैनमेवं वेद यो वा अश्वस्य मेध्यस्य लोमनी वेद अश्वस्यैव मेध्यस्य लोमं लोमं जुहोति अहोरात्रे वा अश्वस्य मेध्यस्य लोमनी यत्सायं प्रातर्जुहोति अश्वस्यैव मेध्यस्य लोमं लोमं जुहोति एतदनुकृतिः स्म वै पुरा अश्वस्य मेध्यस्य लोमं लोमं जुह्वति यो वा अश्वस्य मेध्यस्य पदे वेद अश्वस्यैव मेध्यस्य पदे पदे जुहोति दर्शपूर्णमासौ वा अश्वस्य मेध्यस्य पदे यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेध्यस्य पदे पदे जुहोति एतदनुकृतिः स्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेध्यस्य विवर्तनं वेद अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति असौ वा आदित्योऽश्वः स आहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रं जुहोति अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति एतदनुकृतिः स्म वै पुरा अश्वस्य मेध्यस्य विवर्तने विवर्तने जुह्वति श्रेयो वसीय यत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपज्ञस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
यत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः दर्शा दृष्टा दर्शता विश्वरूपा सुदर्शना आप्यायमानाप्यायमानाप्यायासो नृतेरा आपूर्यमाणा पूर्यमाणा पूरयन्ती पूर्णा पौर्णमासी दाता प्रदाता नन्दो मोदः प्रमोदः आवेशयन् निवेशयन् संवेशनः सगं शान्तः शान्तः आभवन् प्रभवन् सम्भवन् सम्भूतो भूतः प्रस्तुतं विष्णुतगं सग्रस्तुतं कल्याणं विश्वरूपं शुक्रममृतं तेजस्वि तेजस्समिद्धम् अरुणं भानुमन्मरीचिमदभितपत्तवस्वत् सविता प्रसविता दीप्तो दीपयन् दीप्यमानः ज्वलन् ज्वलिता तपन्मितपन् सन्तपन् रोचनो रोचमानः शुम्भो शुम्भमानो वामः सुता सुन्वती प्रसुता सूयमानाभिषूयमाना पीती प्रपा सम्पा तृप्तिस्तर्पयन्ती कान्ता काम्या कामजाता युष्मती कामदुघा अभिशास्तानुमन्ता नन्दो मोदः प्रमोदः आसादयन् निषादयन् सगं सादनः सगं सन्नः सन्नः आभूर्विभूः प्रभोः शम्भोर्भुवः पवित्रं पवयिष्यन् पूतो मेध्यः यशो यशस्वानायुरमृतः जीवो जीविष्यान् स्वर्गो लोकः सहस्वान् सहीयानोजस्वान् सहमानः जयन्नभिजयन् सुद्रविनोदाः आर्द्रपवित्रो हरिकेशो मोदः प्रमोदः अरुणोरुणरजा पुण्डरीको विश्वजिदभिजित् तवाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा కల నవ్వుతోడ కలికి చూపులతోడ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి అలమేలు మంగ బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి
వడ్డించేనంట ప్రగతి
ॐ